न अल्पसंख्यासंख्यातानां न अल्पसंख्यासंख्यातानां न अल्पसंख्यासंख्यातानां पुण्यजन्मनां फलम् पुण्यजन्मनां फलम् पुण्यजन्मनां फलम् पुण्यजन्मनां फलम् फलमिदं यन्मच्छेषता फलमिदं यन्मच्छेषतेक फलमिदं यन्मच्छेषतेक फलमिदं यन्मच्छेषतेक शेषतैकरसात्मज्ञानपूर्वकम् रसात्मयाथात्म्यज्ञानपूर्वकम् शेषतैकरसात्मयाथात्म्यज्ञानपूर्वकम् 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 न अस्मत्संख्यासंख्यातानां पुण्यजन्मनां फलमिदं यन्मच्छेषतैकरसात्मया रसात्मयाथात्म्यज्ञानपूर्वकं संप्रदानम् अपि तु न अल्पसंख्यासंख्यातानां पुण्यजन्मानां फलमिदं यन्मच्छेषतैकरसात्मयाथात्म्यज्ञानपूर्वकं मत्प्रपदनम् अपि तु न अल्पसंख्यासंख्यातानां पुण्यजन्मानां फलमिदं यन्मच्छेषतैकरसात्मयाथात्म्यज्ञानपूर्वकं मत्प्रपदनम् अपि तु न अल्पसंख्यासंख्यातानां पुण्यजन्मानां फलमिदं यन्मच्छेषतैकरसात्मयाथात्म्यज्ञानपूर्वकं मत्प्रपदनम् अपि तु बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते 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 वासुदेवः सर्वमिति स महात्मासु दुर्लभः बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मासु दुर्लभः बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मासु दुर्लभः बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मासु दुर्लभः बहूनां जन्मनां पुण्यजन्मनामन्ते बहूनां जन्मनां पुण्यजन्मनामन्ते अवसाने वासुदेवशेषतैकरसः अहं तदा आयत्तस्वरूप
अहम तदा यत्तस्वरूप अहम तदा यत्तस्वरूप अहम तदा यत्तस्वरूप। तदा यत्तस्वरूपस्थिति प्रवृत्तिः प्रवृत्तिश्च तदा यत्तस्वरूपस्थिति प्रवृत्तिश्च तदा यत्तस्वरूपस्थिति प्रवृत्तिश्च प्रवृत्तिश्च तदा यत्तस्वरूपस्थिति प्रवृत्तिश्च। स च असंख्येयैः कल्याणगुणैः गुणैः स च असंख्येयैः असंख्येयैः कल्याणगुणैः स च असंख्येयैः कल्याणगुणैः स च असंख्येयैः कल्याणगुणैः स च असंख्येयैः कल्याणगुणैः कल्याणगुणैः परत इति ज्ञानवान् भूत्वा परतरः इति ज्ञानवान् भूत्वा परतरः इति ज्ञानवान् भूत्वा परतरः इति ज्ञानवान् भूत्वा। स च असंख्येयैः कल्याणगुणैः परतर इति ज्ञानवान् भूत्वा स च वासुदेव एव मम परमप्राप्यम् स च असंख्येयैः कल्याणगुणैः परतरः इति ज्ञानवान् भूत्वा वासुदेव एव मम परमप्राप्यम् स च असंख्येयैः कल्याणगुणैः परतरः इति ज्ञानवान् भूत्वा वासुदेव एव मम परमप्राप्यम् स च असंख्येयैः कल्याणगुणैः परतरः इति ज्ञानवान् भूत्वा वासुदेव एव मम परमप्राप्यम्। परमप्राप्यं प्रापकञ्च परमप्राप्यं प्रापकञ्च परमप्राप्यं प्रापकञ्च परमप्राप्यं प्रापकञ्च अन्यदपि यन्मनोरथवर्ति अन्यदपि यन्मनोरथवर्ति अन्यदपि यन्मनोरथवर्ति अन्यदपि यन्मनोरथवर्ति अन्यदपि यन्मनोरथवर्ति स एव मम तत् सर्वमिति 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 स मां यो प्रपद्यते मां यो प्रपद्यते मां यो प्रपद्यते मां यो प्रपद्यते माम् उपासते स महात्मा महाधनः महदैश्वर्यः माम् उपास्ते स महात्मा महामनाः सुदुर्लभः दुर्लभतरः लोके माम् उपास्ते स महात्मा महामनाः सुदुर्लभः दुर्लभतरः लोके माम् उपास्ते स महात्मा महामनाः सुदुर्लभः दुर्लभतरः लोके। बहूनां जन्मनां पुण्यजन्मनामन्ते अवसाने वासुदेवशेषतैकरसोऽहं तदा यत्तस्वरूपस्थितिप्रवृत्तिः स च प्रवृत्तिश्च स च अहङ्कारैः कल्याणगुणैः परत इति ज्ञानवान् भूत्वा वासुदेव एव मम शरणपरमप्राप्यं प्रापकञ्च अन्यदपि यन्मनोरथवर्ति स एव मम तत्सर्वम् इति यो माम् अभिजानाति यो मां प्रपद्यते मामुपास्ते स महात्मा महामनः महात्मा महामनाः सुदुर्लभः दुर्लभतरः लोके
बहूनां जन्मनां पुण्यजन्मनां अन्ते अवसाने वासुदेवशेषतैकरसः अहं तदा यत्स्वरूपस्थितिप्रवृत्तिश्च स च असङ्ख्येयैः कल्याणगुणैः परतरः इति ज्ञानवान् भूत्वा वासुदेव एव मम परमप्राप्यं प्राप्यकञ्चान्यदपि यन्मनोरथवर्ति स एव मम तत् सर्वमिति स एव मम तत् सर्वमिति स एव मम तत् सर्वमिति मां यो प्रपद्यते माम् उपास्ते स महात्मा महामनाः सुदुर्लभः दुर्लभतरः लोके बहूनां जन्मनां पुण्यजन्मनाम् अन्ते अवसाने वासुदेवशेषतैकरसः अहं तदा यत्तदा यत्तस्वरूपस्थितिप्रवृत्तिश्च स च असङ्ख्ययैः असङ्ख्येयैः कल्याणगुणैः परतरः इति ज्ञानवान् भूत्वा वासुदेव एव मम परम प्राप्यं प्रापकञ्च अन्यदपि यन्मनोरथवर्ति स एव मम तत् सर्वमिति मां यो प्रपद्यते माम उपास्ते स महात्मा महामनाः सुदुर्लभः दुर्लभतरः लोके बहूनां जन्मनां पुण्यजन्मनाम् अन्ते अवसाने वासुदेवशेषतैकरसः अहं तदा यत्तस्वरूपस्थितिप्रवृत्तिश्च स च असङ्ख्येयैः कल्याणगुणैः परतरः इति ज्ञानवान् भूत्वा वासुदेव एव मम परमप्राप्यं प्रापकञ्च अन्यदपि यन्मनोरथवर्ति स एव मम तत् सर्वमिति मां यो प्रपद्यते माम् उपास्ते स महात्मा महामनाः सुदुर्लभः दुर्लभतरः लोके वासुदेवस्सर्वमित्यस्य अयमेवार्थः वासुदेवस्सर्वम् इत्यस्य अयमेव अर्थः वासुदेवस्सर्वम् इत्यस्य अयमेव अर्थः वासुदेवस्सर्वम् इत्यस्य अयमेव अर्थः प्रियो हि ज्ञानिनोत्यर्थम् प्रियो हि सजम प्रियः प्रियो हि ज्ञानिनोत्यर्थम् प्रियो हि ज्ञानिनोत्यर्थम् प्रियो हि ज्ञानिनोत्यर्थम् अहं सजम प्रियोत्यर्थम् अहम् आस्थित ज्ञानिनोत्यर्थम् अहम् अत्यर्थमहम् अहमैन अत्यर्थमहमैन तो अत्यर्थमहम् अच्छा प्रियो हि ज्ञानिनोत्यर्थम् अहम् प्रियो हि ज्ञानिनोत्यर्थमहम् प्रियो हि ज्ञानिनोत्यर्थमहम् प्रियो हि ज्ञानिनोत्यर्थमहम् स च मम प्रियः स च मम प्रियः स च प्रिय स च मम प्रियः आस्थितः स हि युक्तात्मा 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 मामेवानुत्तमां गतिम् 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 इति प्रक्रमात् इति प्रक्रमात् इति प्रक्रमात् इति प्रक्रमात् वासुदेवः सर्वमित्यस्य अयमेवार्थः प्रियो हि ज्ञानिनोत्यर्थमहम् अत्य आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् इति प्रक्रमात् वासुदेवः सर्वं
इत्यस्य अयमेव अर्थः प्रियो हि ज्ञानिनोत्यर्थमहम् आस्थितस्स हि युक्तात्मा मामेवानुत्तमं गतिम् इति प्रकृमात् वासुदेवः सर्वम् इत्यस्य अयमेव अर्थः प्रियो हि ज्ञानिनोत्यर्थमहम् आस्थितस्स हि युक्तात्मा मामेवानुत्तमं गतिम् इति प्रकृमात् वासुदेवः सर्वम् इत्यस्य अयमेव अर्थः प्रियो हि ज्ञानिनोत्यर्थमहम् आस्थितस्स हि युक्तात्मा मामेवानुत्तमं गतिम् इति प्रकृमात् ज्ञानवान् च अयम् उक्तलक्षण एव ज्ञानवान् च अयम् उक्तलक्षण एव ज्ञानवांश्चायमुक्तलक्षण एव ज्ञानवाश्च अयम् उक्तलक्षणात् एव सन्धि ज्ञानवाश्च अयम् उक्तलक्षण एव ज्ञानवाश्च अयम् उक्तलक्षण एव ज्ञानवाञ्च अयम् उक्तलक्षण एव यही ना अस्यैव पूर्वोक्तज्ञानित्वात् अस्यैव पूर्वोक्तज्ञानित्वात् अस्यैव पूर्वोक्तज्ञैव अस्यैव पूर्वोक्तज्ञानित्वात् अस्यैव पूर्वोक्तज्ञानित्वात् अस्यैव पूर्वोक्तज्ञानित्वात् भूमिराप इत्यारभ्य भूमिरापः इत्यारभ्य भूमिरापः इत्यारभ्य भूमिरापः इत्यारभ्य अहङ्कार इति मम मे भिन्ना प्रकृतिरष्टधा अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा अपरस्येयमितस्त्वन्याम् अपरेयमितस्त्वन्याम् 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 प्रकृतिम् विद्धि मे पराम् जीवभूताम् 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 इति हि चेतना चेतनस्य प्रकृतिद्वयस्य इति हि चेतना चेतनस्य प्रकृतिद्वयस्य परमपुरुषशेषतैकरसता उक्ता परमपुरुषशेषतैकरसता उक्ता परमपुरुषशेषतैकरसता उक्ता परमपुरुषशेषतैकरसता उक्ता भूमिरापः इत्यारभ्य अहङ्कार इति मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूताम् इति हि चेतना चेतनस्य प्रकृतिद्वयस्य परमपुरुषशेषतैकरसता उक्ता भूमिरापः इति आरभ्य अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूताम् इति हि चेतना चेतनस्य प्रकृतिद्वयस्य परमपुरुषशेषतैकरसना उक्ता शेषतैकरसता उक्ता शेषतैकरसता उक्ता भूमिरापः इति आरभ्य अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा
अपरे अयमितस्त्वन्याम प्रकृतिं विद्धि मे पराम जीव भूताम इति हि चेतना चेतनस्य प्रकृतिद्वयस्य परम पुरुष शेषतैकरसता उक्ता भूमिरापः इति आरभ्य अहंकार इति यम मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्याम प्रकृतिं विद्धि मे पराम जीव भूताम इति हि चेतना चेतनस्य प्रकृतिद्वयस्य परम पुरुष शेषतैकरसना रसता उक्ता अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा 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 मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय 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 अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय इत्यारभ्य अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय इत्यारभ्य अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय इत्यारभ्य अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय इत्यारभ्य ये चैव सात्विका भावा ये चैव सात्विका भावा ये चैव सात्विका भावा ये चैव सात्विका भावा राजभवा राजसास्तामसाश्च ये राजसास्तामसाश्च ये राजसास्तामसाश्च ये राजसास्तामसाश्च ये ये चैव सात्विका भावा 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 राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि मत्त एवेति तान् विद्धि मत्त एवेति तान् विद्धि मत्त एवेति तान् विद्धि नत्वहं तेषु ते मयि नत्वहं तेषु ते मयि नत्वहं तेषु ते मयि नत्वहं तेषु ते मयि मत्त एवेति तान् विद्धि नत्वहं तेषु ते मयि मत्त एवेति तान् विद्धि नत्वहं तेषु ते मयि मत्त एवेति तान् विद्धि नत्व नत्वहं तेषु ते मयि इति प्रकृतिद्वयस्य इति प्रकृतिद्वयस्य इति प्रकृतिद्वयस्य इति प्रकृतिद्वयस्य कार्यकारणोभयावस्थस्य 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 कार्यकारणोभयावस्थस्य
పరమపురుషాయత్తస్వరూపస్థితి స్వరూపస్థితి ప్రవృత్తిత్వం స్వరూపస్థితి ప్రవృత్తిత్వం స్వరూపస్థితి ప్రవృత్తిత్వం స్వరూపస్థితి ప్రవృత్తిత్వం స్వరూపస్థితి ప్రవృత్తిత్వం పరమపురుషస్య చ సర్వైః ప్రకారైః పరమపురుషస్య చ సర్వైః ప్రకారైః పరమపురుషస్య సర్వైః ప్రకారైః సర్వస్మాత్ పరతరత్వం ఉక్తం జ్ఞానవాంఛాయముక్తలక్షణ ఏవ అస్యైవ భూపూర్వోక్తజ్ఞానిత్వాత్ భూమిలాభః ఇత్యారభ్య అహంకార ఇతీయం మే భిన్నా ప్రకృతిరష్టథా అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం ఇతి హి చేతనాచేతనస్య ప్రకృతిద్వయస్య పరమపురుషశేషదైకరసతా ఉక్తా ఏవం కృత్స్య జగత ప్రభవ ప్రయస్తామత్తర్వతరన్నాన్యత్కించిదస్తి ధనంజయా ఇత్యారభ్య ఏచైవ సాత్విక భావ రాజసాస్తామసాశ్చ ఏ మత్త ఏవేదితాన్ విద్ధి దత్తహం తేషుతే క్వచిత్ తేషుతే మయి ఇది ప్రకృతిద్వయస్య కార్యకారణోభయావస్థస్య పరమపురుషాయత్త స్వరూపస్థితి ప్రవృత్తిత్వం పరమపురుషే చ పరమపురుషస్థితి సర్వైః ప్రకారైః సర్వస్మాత్ పరతరత్వం ఉక్తం అత సేవాత్మజ్ఞానీ ఇతి ఉచ్యతే జ్ఞానవాంచ అయం ఉక్తలక్షణమేవ అస్య ఏవ పూర్వోక్తజ్ఞానిత్వాత్ భూమిరాపః ఇతి ఆరభ్య అహంకార ఇతీయం మే భిన్నా ప్రకృతిరష్టథా అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం ఇతి హి చేతనాచేతనస్య ప్రకృతిద్వయస్య పరమపురుషశేషతైకరసతా ఉక్తా అహం కృత్స్నస్య జగతః ప్రభవః ప్రళయస్తథా మత్తః పరతరం నాన్యత్ కించిదస్తి ధనంజయ ఇత్యారభ్య యే చైవ సాత్వికా భావా రాజసాస్తామసాశ్చ యే మత్త ఏవేతి తాన్ విద్ధి నత్వహం తేషు తే మయి ఇది ప్రకృతిద్వయస్య కార్యకారణోభయావస్థస్య పరమపురుషాయత స్వస్వరూపస్థితి ప్రవృత్తిత్వం పరమపురుషస్య చ సర్వైః ప్రకారైః సర్వస్మాత్ పరమతత్వం ఉక్తం అత స ఏవ అత్ర జ్ఞానిః ఇతి ఉచ్యతే జ్ఞానవాంచ అయం ఉక్తలక్షణం ఏవ అస్య ఏవ పూర్వ ఉక్తలక్షణ ఏవ
अस्य एव पूर्वोक्त ज्ञानित्वात् भूमिरापः इति आरभ्य अहंकार इति यम्मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूताम् इति हि वक्षते इति हि चेतना चेतनस्य प्रकृतिद्वयस्य परमपुरुषशेषतैकरसता उक्ता अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय इत्यारभ्ये ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि इति प्रकृतिद्वयस्य कार्यकारणो भयावस्थस्य परमपुरुषायत्त स्वस्वरूपस्थितिप्रवृत्तित्वं परमपुरुषस्य स परमपुरुषस्य च सर्वैः प्रकारैः सर्वस्मात् परतरत्वम् उक्तम् अतस एव अत्र ज्ञानी इति उच्यते ज्ञानवान् च अयम् उक्तलक्षण एव अस्य एव पूर्वोक्त ज्ञानित्वात् भूमिरापः इति आरभ्य अहंकार इति यम् मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूताम् इति हि चेतना चेतनस्य प्रकृतिद्वयस्य परमपुरुषशेषतैकरसता उक्ता अहं कृत्स्नस्य जगतः प्रभवप्रलयस्तथा मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय इत्यारभ्य ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि इति प्रकृतिद्वयस्य कार्यकारणो भयावस्थस्य परमपुरुषायत्त स्वस्वरूपस्थितिप्रवृत्तित्वं परमपुरुषस्य च सर्वैः प्रकारैः सर्वस्मात् परतत्वम् उक्तम् अत स एव अत्र ज्ञानी इति उच्यते पूरा बोल दो ना कर अगर चले पूरा अभी आधा घंटा है हाँ एक चल 20 बात हो जाएगा फिर पूरा कंट एक पांच साथ ले लेंगे तस्य ज्ञानिनो दुर्लभत्वमेवोपपादयति तस्य ज्ञानिनो दुर्लभत्वम् एव उपपादयति तस्य ज्ञानिनो दुर्लभत्वम् एव उपपादयति तस्य ज्ञानी कामैस्तैस्तैर्हतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं नियममास्थाय प्रकृत्यानियतास्वया तं नियममास्थाय प्रकृत्यानियतास्वया तस्य ज्ञानिनो दुर्लभत्वमेवोपपादयति
कामैस्तैस्तैर्हतज्ञानाः प्रपद्यन्ते अन्यदेवताः काम तं तं नियममास्थाय प्रवृत्त्या नियताः सदा तस्य ज्ञानिनो दुर्लभत्वम् एव उपपादयति कामैस्तैस्तैर्हतज्ञानाः प्रपद्यन्ते अन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियता स्वया कामेस्तेस्तेर्हतज्ञाना प्रपद्यन्ते अन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियता स्वया कामैस्तेस्तेर्हतज्ञानाः प्रपद्यन्ते अन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियता स्वया सर्वे एव हि लौकिकाः पुरुषाः सर्वे एव हि लौकिकाः पुरुषाः सर्वे एव हि लौकिका पुरुषाः सर्वे एव सर्वे एव हि लौकिका पुरुषाः स्वया प्रकृत्या पापवासनया स्वया प्रकृत्या पापवासनया पापवासनया स्वया प्रकृत्या पापवासनया स्वया प्रकृत्या पापवासनया गुणमय भवविषयतया भुवगत भावविषयया गुणमय भाव विषयया नियता नित्यान्विताः तैः स्ववासनारूपैः तैस्तैः स्ववासनानुरूपैः स्वैतैस्तैः स्ववासनानुरूपैर्गुणमयैरेव तैः स्ववासनानुरूपैः गुणमयैः एव तैः स्ववासनानुरूपैः गुणमयैः एव तैः स्ववासनारूपैः वासनानुरूपैः गुणमयैः एव कामैः इच्छाविषयभूतैः हृतमत्स्वरूपविषयज्ञानाः तत्तत्कामसिद्ध्यर्थम् अन्यदेवताः मद्व्यतिरिक्ताः केवलेन्द्रादिदेवताः तं तं नियमम् आस्थाय
தத்தேவதா விசேஷ மாத்திர ப்ரீணனாய தேவதா விசேஷ மாத்திர ப்ரீணனாய தேவதா விசேஷ மாத்திர ப்ரீணனாய தேவதா விசேஷ மாத்திர ப்ரீணனாய நியாய அசாதாரணம் நியமமாஸ்தாய அசாதாரணம் நியமாம் நியமமாஸ்தாய அசாதாரணம் நியமம் ஆஸ்தாய அசாதாரணம் நியமம் ஆஸ்தாய ப்ரபத்யந்தே தாயேவ ஆஸ்ரித்ய அர்ச்சயந்தே ப்ரபத்யந்தே தாயேவ ஆஸ்ரித்ய அர்ச்சயந்தே ப்ரபத்யந்தே தாயேவ ஆஸ்ரித்ய அர்ச்சயந்தே ப்ரபத்யந்தே தாயேவ ஆஸ்ரித்ய அர்ச்சயந்தே தஸ்ய ஜ்ஞானினோ துர்லபத்வமேவோபபாரயதி காமைஸ்தைஸ்தைர்ஹ்ருதஜ்ஞானா ப்ரபத்யந்தேன்யதேவதாஹ தம் தம் நியமமாஸ்தாய ப்ரகிருத்யா நியதா ஸ்வயா சர்வே ஏவ ஹி லௌகிகாஃ புருஷா ஸ்வயா ப்ரகிருத்யா பாபவாசனயாஃ குணமய பாவ விஷயயா நியதா நித்யான்விதாஹ தைஸ்தைஸ்வஸ்வவாசனானுரூபைர் குணமயைரேவ காமைஹி இச்சா விஷயபூதைர் ஹ்ருதமத்ஸ்வரூப விஷயஜ்ஞானாஹ இச்சா விஷயபூதைர் ஹ்ருதமத்ஸ்வரூப விஷயஜ்ஞானாஹ தத்தத்காமசித்யர்த்தம் அன்யதேவதாஹ மத்வ்யதிரிக்தாஹ கேவலேந்திரியதேவ இந்திராதிதேவதாஹ தம் தம் நியமமாஸ்தாய தத்தத்தேவதா விசேஷமாத்ர ப்ரீரணா ப்ரே ப்ரீணனாய அசாதாரணம் நியமமாஸ்தாய ப்ரபத்யந்தே தாயேவ ஆஸ்ரித்யார்ச்சயந்தே தஸ்ய ஜ்ஞானினோ துர்லபத்வம் ஏவ உபபாதயதி காமேஸ்தேஸ்தே ஹ்ருதஜ்ஞானாஹ ப்ரபத்யந்தே அன்யதேவதாஹ தம் தம் நியமமாஸ்தாய ப்ரகிருத்யா நியதா ஸ்வயா சர்வ ஏவ ஹி லௌகிகாஹ புருஷாஹ ஸ்வயா ப்ரக்ருத்யா பாப வாசனயா குணமய பாவ விஷயா விஷயயா நியதா நியதா நித்யான்விதாஹ தைஹி தைஹி ஸ்வவாசனானுரூபைஹி குணமயைஹி ஏவ காமேஹி இச்சா விஷய பூதைஹி ஹ்ருதமத்ஸ்வரூப விஷய ஜ்ஞானாஹ தத்தத் காமா காமசித்யர்த்தம் அன்யதேவதாஹ மத்வயதிரிக்தாஹ கேவலேந்திராதிதேவதாஹ தம் தம் நியமம் ஆஸ்தாய தத்தேவதா விசேஷ மாத்திர ப்ரீணனாய அசாதாரணம் நியமம் ஆஸ்தாய ப்ரபத்யந்தே தாம் ஏவ ஆஸ்ரித்ய அர்த்தயந்தே தஸ்ய ஜ்ஞானினோ துர்லபத்வம் ஏவ உபபாதயதி காமேஸ்தேஸ்தே ஹ்ருதஜ்ஞானாஹ ப்ரபத்யந்தே அன்யதேவதாஹ தம் தம் நியமமாஸ்தாய ப்ரகிருத்யா நியதா ஸ்வயா சர்வ ஏவ ஹி லௌகிகாஹ புருஷாஹ ஸ்வயா ப்ரகிருத்யா பாபவாசனயா குணமயா பாவ விஷயயா நியதா நித்யான்விதாஹ தைஹி தைஹி ஸ்வவாசனானுரூபைஹி குணமயைஹி ஏவ காமைஹி இச்சா விஷய பூதைஹி ரதமத்ஸ்வரூப விஷய ஜ்ஞானாஹ தத்தத் காமா காமசித்யர்த்தம் அன்யதேவதாஹ மத்வயதிரிக்தாஹ கேவலேந்திராதிதேவதாஹ தம் தம் நியமம் ஆஸ்தாய தத்தேவதா விசேஷ மாத்திர ப்ரீணனாய அசாதாரணம் நியமம் ஆஸ்தாய ப்ரபத்யந்தே தாயேவ ஆஸ்ரித்ய அர்ச்சயந்தே தஸ்ய ஜ்ஞானினோ துர்லபத்வம் ஏவ உபபாதயதி காமேஸ்தேஸ்தே ஹ்ருதஜ்ஞானாஹ ப்ரபத்யந்தே அன்யதேவதாஹ
తం తం నియమమాస్థాయ ప్రకృత్యా నియతా స్వయా సర్వ ఏవ హి లౌకికాః పురుషాః స్వయా ప్రకృత్యా పాపవాసనయా గుణమయ భావ విషయయా నియతా నిత్యాన్వితాః తైః స్వవాసనానురూపైః గుణమయైః ఏవ కామైః ఇచ్ఛా విషయ భూతైః హృతమత్స్వరూప విషయ జ్ఞానాః తత్కామసిద్ధ్యర్థం అన్యదేవతాః మద్వయతిరిక్తాః కేవలేంద్రాదిదేవతాః తం తం నియమం ఆస్థాయ తత్తత్ దేవతా విశేష మాత్ర ప్రీణనాయ అసాధారణం నియమం ఆస్థాయ ప్రపద్యంతే తాం ఏవ ఆశ్రిత్య అర్చయంతే.